नमस्ते भगिनी। अथ नमस्ते भगिनी। अथ श्रीमन्नारायणीयं 32तमं दशकं मत्स्यावतारवर्णनं। पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽध्यधकाण्डकल्पे निद्रोन्मुखब्रह्ममुखादृतेषु वेदेष्वदित्सः किल मत्स्यरूपम्। सत्यव्रतस्य त्रमिलाधिभर्तुः नदीजले पर्यतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यथाः कश्चन बालमीनः। क्षिप्तं जले त्वां चकितौ विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चान्नशिषे विभो त्वम्। योगप्रभावाद् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्ठो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः। प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुप्ते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन् युद्धूर्णमानः शरणय्ययौ त्वाम् धरान् त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृति योजनलक्ष्यदीर्घां दधानमुच्चैस्तरतेजसन्त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः। आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः। कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तम् वैवस्वताख्यं मनुमादधानः क्रोधधयग्रीवमभुद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये प्रीत्य हृदे ददानः प्रभञ्जनागारपते प्रपायाः। इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम 32तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। उत्तमं भगिनी, नैस् रेसिटेशन्। धन्यवाद भगिनी। फोर्थ श्लोका थर्ड पाद भगिनी। पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः। First time it was Didrikshamenam. दिदृक्षुमेनं. Yeah, it is now it's correct. Okay. Sixth shloka, second pada bhagini. Fifth. Sixth. Now रूप दरान् त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहस्तदाते. That is hustadate. It is not hastadate. Hustadate. Hustadate. Yes. And the ninth shloka, fourth pada. Ninth. क्रोधाधयग्रीवमभिद्रुतो भूः. Okay.
Okay, the first time it was Krodha Dayagriva. That Dida No. was not there. Oh, Krodha. Now you Gro. said Dha. Okay. Now it's correct. Okay, Bhagini. Okay. ಧನ್ಯವಾದ ಭಗಿನಿ. ಧನ್ಯವಾದ. अथ श्रीमन्नारायणीयं द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम् पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधित्स किल मत्स्यरूपम् सत्यौ वृतस्य द्रिमिलाधिभर्तुः नदीजले तर्पयतस्तदानीम् हराञ्जलौ सञ्ज्वलिताकृतिस्वम् अदृश्यथा कश्चन बालमीनः क्षिप्तञ्जले त्वां चकितौ विलोक्य निन्ये भूपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशीं च कूपम् पापीं सरश्चानशिषे विभो त्वम् योगप्रभावाद् भवदाज्ञयैव नीतस्ततस्त्वं मुनिनापयोधिम् पृष्टो मुना कल्पदिदृक्षुमेनम् सप्ताहमास्वेदि वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन् युद्घूर्णमानः शरणय्ययौ त्वाम् धरान् त्वदादेशकरीमवाप्ताम् नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृति योजनलक्षदीर्घाम् दधानमुच्चैस्तरतेजसन्त्वाम् निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो निवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यौ व्रतभूमिपन्तम् वैवस्वताख्यं मनुमादधानः क्रोधाधयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्चनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते. Excellent, Bhagini. Uttama, very nice. No corrections. धन्यवाद. ಧನ್ಯವಾದ. नमस्ते भगिनी. नमस्ते भगिनी. अथ श्रीमन्नारायणीयं द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम् पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वदित्सः किल मत्स्यरूपम्
सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यथाः कश्चन बालमीनः क्षिप्तञ्जले त्वाञ्चकितौ विलोक्य निन्येऽम्बुपात्रेण मुनिः स्वगेहम् स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वम् योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वतन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमुपारवारिण्युद्घूर्णमानः शरणय्ययौ त्वाम् दरान्द्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमद्भुतेराविरभूर्महीयान् झषाकृति योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे धरणिं बभन्थुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् परोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तं वैवस्वताख्यं मनुमाथधानः क्रोधाद्धयग्रीवमभिद्रुतो भूः स्वत्तुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये प्रीतहृते दधानः प्रभञ्जनागारपते प्रभायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम 32तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। Bagini, nice. Only 2 places. சொல்லுங்க. ஆறாவது ஸ்லோகால 4வது பாதம். त्वमम्बुधेराविरभूर्महीयान्. இப்ப கரெக்ட். Now it's correct. And அதே மாதிரி 9th ஸ்லோகால first பாதம். கல்பாவதௌ சப்தமுனீன் பரோவத். ಅದು ಪರೋವತ್ ಇಲ್ಲ, ಪುರೋವತ್. ಪುರೋವತ್. ಧನ್ಯವಾದ ಭಗಿನಿ. ನಮಸ್ತೆ ಭಗಿನಿ. ನಮಸ್ತೆ ಭಗಿನಿ. ಅಥ ಶ್ರೀಮನ್ನಾರಾಯಣೀಯಂ 32ತಮಂ ದಶಕಂ ಮತ್ಸ್ಯಾವತಾರವರ್ಣನಂ ಪುರಾ ಹಯಗ್ರೀವ ಮಹಾಸುರೇಣ ಷಷ್ಠಾಂತರಾಂತೋದ್ಯತಕಾಂಡಕಲ್ಪೆ ನಿತ್ರೋನ್ಮುಖ ಬ್ರಹ್ಮಮುಖಾಧೃತೇಷು ವೇದೇಶ್ವಧಿ ಸಹ ಕಿಲ ಮತ್ಸ್ಯರೂಪಂ ಸತ್ಯವ್ರತಸ್ಯ द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ
कराञ्चलौ सञ्ज्वलिता कृतिस्त्वम् अदृश्यतः कश्चन बालमीनः क्षिप्तञ्जले त्वां चकितौ विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशीञ्च कूपं वापिं शरश्चा नशिषे विभो त्वम् योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पति तृक्षुमेनं सप्ताहमास्वेति वदन्न यासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुप्ते भूमितले मुनीन्द्रः सप्तर्षिभिः साधमपारवारिन् युद्घूर्णमाणः शरणै ययौ त्वाम् धारां त्वदा देशकरीमवाप्तां नौरूपिणीमारुरुहुस्तथा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमुम्बुधेराविरभू महीयान् झषाकृति योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसन्त्वाम् निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणीं पबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो निर्वरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्थं वैवस्वताख्यं मनुमादधानः क्रोधाद्दयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गशतवक्षसन्तं निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये प्रीतकृते ददानः प्रभञ्जनाकारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम 32तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। Namaste, Bhagini. Sorry, I'm not hearing you.
ஆமா பத்னி ரெக்கார்டிங் போயிட்டா இருக்கு. நெக்ஸ்ட் யார இது பண்ணணும்? தேவி பக்னி, தேவி சிவா. தேவி பக்னி இல்லையே, இல்லையா? ஸ்ரீதேவி தான் இருக்காங்க அவங்க. ஓகே, நீங்க ஸ்ரீதேவி எது பண்ணுங்க. Devi Bhagini has a message that she will join. She asked you to message her and she's out of Zoom. She said, when you Yes, ask her, she will join. I have messaged her. You recite Okay. Bhagni. You Okay. recite, no problem. Okay. Let her come and join. Okay. Namaste Bhagini. Namaste. अथ श्रीमन्नारायणीयं द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम् पुरा हयग्रीवमहासुरेण षष्ठान्तरान्त्योद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखादृतेषु वेदेष्वधित्सखिलमत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यताः कश्चन बालमीनः क्षिप्तञ्जले त्वाञ्चकितौ विलोक्य निन्येऽम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीञ्च कूपं वापीं सरश्चानसिषे विभो त्वं योगप्रभावाद् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्न यासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन् युत्कूर्णमानः शरणय्ययौ त्वाम् धरान्त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृतियोजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तं वैवस्वताख्यं मनुमादधानः क्रोधादयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते
Nice, Bhagini. Uttamam. Thank you. No corrections. Dhanyavada, Bhagini. Nice recitation. Namaste, Bhagini. Namaste, Bhagini. अथ श्रीमन्नारायणीयं त्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनं पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽत्यतकाण्डकल्पे निन्द्रोन्मुखब्रह्ममुखादृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं Bhagini, on कदा your video, please your video is off. My video is already on, Bhagini. To me, you are not seeing it, Bhagini? Yeah, now only I'm able to see. Yes, start. अथ श्रीमन्नारायणीयं द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनं पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽत्यतकाण्डकल्पे निन्द्रोन्मुखब्रह्ममुखाद्धृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्चलौ सञ्ज्वलिता कृतिस्त्वम् अदृश्यतः कश्चन बालमीनः क्षिप्तञ्जले त्वां सकितौ विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीञ्च कूपं वापिं सरश्चानशिषे विभो त्वम् योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पति तृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुप्ते भूमितले मुनीन्द्रः सप्तर्षिभिः साधमपारवाणिन् उद्घूर्णमानः शरणै ययौ त्वां धरां त्वदा देशकरीमवाप्तां नौरूपिणी मारुरुहुस्तदा ते तत्कम्पकं प्रेक्षु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् जक्षाकृति योजनलक्षदीर्घां तधानमुच्चैस्तरतेजसन्त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणीं पबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो निर्वरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तं वैवस्वताख्यम् अनुमादधानः क्रोधाद्धयग्रीवमभिहृतो भूः स्वतुङ्गशृङ्गशतवक्षसन्तं निपात्य दैतन्निगमान् गृहीत्वा विरिञ्चये प्रीतकृते तदा नः प्रभञ्जनाकारपते प्रपायाः इति श्रीमन्नारायणीये द्वात्रिंशत्तमं इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Nice, Bhagini. Fifth shloka, second pada, Bhagini.
प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुप्ते भूमितले मुनीन्द्रः Finish it off. सप्तर्षिभिः उद्घूर्णमाण शरणैययौ त्वाम्. This has to be recited continuously, Bhagini. Saptarshibhih sadhamaparavariniudghornaman sharanayayau tvam. Okay, Bhagini. Okay? Mhm. Yes. That's all, Bhagini. Oh, ಧನ್ಯವಾದ ಭಗಿನಿ, ಧನ್ಯವಾದ.